ओम ज्ञानो भद्राकृतो यन्तु विश्वतो दग्धासु अपरितासु उद्भिद देवानो यथा सदमिद्भिदे असंत प्रायु रक्षितारो दिवे दिवे देवानां भद्रा समुत्तीर्णुजीयतां देवानांगं सरभिनो निवर्ततां देवानांगं सख्यमुपसेदिमां वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्र अदितिं रक्षमस्त्रिधं हरिमलं वरुणग्वं सोमश्विना सरस्वतीन सुभगामयस्करत् तन्नो वातो मयो भूवातु भेषज तन्माता पृथ्वी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भूस्तदश्विना श्रुतं धिष्णया युम्मा तमीशानं जगतुस्तस्थुस्पतिन्धियं जिन्वमवसे हूमहे वयं पूषाणो यथार्वेदा साम सद्वृधे रक्षिता प्रायुरब्ध स्वस्तये स्वस्ति वाचनम् स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूका विश्वभेदाः स्वस्ति नस्तार्यक्षो वरिष्ठनेमिः स्वस्ति न बृहस्पतिर्दधातो विद्वत्स्वा मरुतः पृथ्वीमात्रा शुभं द्यावानो विद्धेषु जगमया अग्निः जीवा मनवा सूर्यचक्षसो विश्वेनो देवायवसागमन्ये भद्रं कणिवीरिर्वाम देवा भद्रं पश्येमाक्षिभिर्जत्राः स्त्रीरङ्गैस्तुष्टुवाढग्वं सस्तनूभिर्वशो महिदेवै तं जदायु शतमिन्नु सरदौ वन्ति देवा यत्रा नश्चक्रायरसन्तनूनाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिलिखतायुर्गन्तोः अदतिर्दौरदतिरन्तरिक्ष अदतिर्माता स पिता स पुत्रः विश्वदेवः यदतिः पञ्चजना अदतिर्जातम् अदतिर्जनित्वं मा ॐ देवः शान्तिरन्तरिजगुं शान्तिः पृथिवीः शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिः ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्ना कुरुजाभ्यो अभयं नः पशुभ्यः मङ्गलानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसोमम् अहं जानि गर्वधमा त्वं जासि गर्वधम्मा ॐ अम्बे अम्बिके अम्बालिके नामान्यति कश्चन सतंसस्वकः सुभद्रकां कां पीलवासिनीम्।